लिब्रियोफिस राइटर मध्ये विविधस्तम्भपङ्क्तिषु वृत्तपत्राणां रचनाविषयकेऽस्मिन् पाठे भवद्भ्यः स्वागतम्। पाठेऽस्मिन् वयं लिब्रियोफिस राइटर मध्ये वृत्तपत्रं कथम् आरचनीयं, तत्रस्थानि कतिचन कार्याचरणानि च ज्ञास्यामः। अत्र वयं GNU/लिनक्स अपि च लिब्रियोफिस सूटे 334 इत्येतयोः उपयोगं कुर्मः। वृत्तपत्रमिति किञ्चन प्रकाशनमस्ति यच्च ग्राहकेभ्यः नियमितसमयावधौ वितीर्यते। उदाहरणार्थं नियतकालिकाः, करपत्राणि इत्यादीनि। अस्मिन् विविधस्तम्भपङ्क्तयः भवन्ति येन पाठकाः विविधविभागेषु विद्यमानान् लेखान् सरलतया पठितुं शक्नुवन्ति। लिब्रियोफिस राइटर द्वारा वयं तादृशानि वृत्तपत्राणि आरचयितुं शक्नुमः येषु सरलतया वेगेन च पठितुं योग्याः लेखाः भवन्ति। अधुना क्रमशः फाइल, न्यू अपि च टेक्स्ट् डॉक्युमेंट विकल्पान् नुत्त्वा नूतनसञ्चिकाम् उद्घाटयन्तु। इमां सञ्चिकां न्यूजलेटर इति नाम्ना रक्षन्तु। अधुना अस्मत्सविधे न्यूजलेटर इति नाम्ना नूतनसञ्चिका अस्ति। अधुना अस्माकं सञ्चिकायां स्तम्भपङ्क्तीः योजयामः। एवं योजयितुं प्रथमं मेन्युबार मध्ये फॉर्मेट् पिञ्जं नुत्त्वा अनन्तरं कोलम्न्स् इत्यत्र नुदन्तु। विविधविकल्पयुता काचित् संवादपेटिका दृश्यते। भवदीष्टस्तम्भपङ्क्तीः चेतुं, तासां वैशाल्यं स्थानं च व्यवस्थापयितुं, विभाजकरेखायाः विविधलक्षणानि व्यवस्थापयितुं च अस्यां पेटिकायां बहवः विकल्पाः वर्तन्ते। वयं कोलम्न्स् इत्यत्र मौल्यं 2 इति व्यवस्थापनेन अस्यै सञ्चिकायै स्तम्भद्वयं चिनुमः। कोलम्न्स् इत्यस्य पार्श्वस्थानि चित्रकानि स्तम्भस्य विविधशैलीः प्रदर्शयति। अत्र द्वितीयशैलीं चिनुमः। अपि च अवशिष्टलक्षणानां मौल्यानि औत्सर्गिकरूपेणैव स्थापयामः। अपि च ओक पिञ्जं नुदामः। पश्यन्तु, लेखस्थाने स्तम्भद्वयं दृश्यते। वयं प्रथमस्तम्भे लेखनं लिखामः। एतस्मै नेचर इति शीर्षकं दत्त्वा इदं बोल्ड कृत्वा अक्षराकृतिं 15 इति वर्धयामः। अपि च शीर्षकस्याधः तत्सम्बद्धलेखनं लिखामः। अत्र अवधीयताम्, कर्सर इति प्रथमस्तम्भस्य अन्तं यदा प्राप्नोति तदा स्वयं द्वितीयस्तम्भं प्रति गच्छति। भवन्तः स्तम्भस्यास्य अन्तः चित्राणि योजयित्वा तच्चित्राणि स्तम्भाकृत्यनुगुणं व्यवस्थापयितुं शक्नुवन्ति। अधुना अत्र किञ्चित् स्थानं त्यक्त्वा अस्मिन् स्तम्भे अपरं लेखनं लेखितुं शक्नुवन्ति। वयमधुना बोल्ड अक्षरैः 15 अक्षराकृत्यां च स्पोर्ट्स् इति शीर्षकं लिखित्वा तस्याधः लेखनं लिखामः। एवं लेखनद्वयम् एकवारमेव पठितुं स्तम्भाः साहाय्यं कुर्वन्ति। अधुना कतिचन वाक्यानि वयं निष्कासयामः, येन च अस्माकं लेखनं प्रथमस्तम्भे एव समाप्तिमेष्यति। अनन्तरम् अग्रिमस्तम्भाय गन्तुं इन्सर्ट् पिञ्जस्योपरि नुत्त्वा तत्र मैन्युअल् ब्रेक उपरि नुदन्तु। अधुना दृश्यमानायां संवादपेटिकायां कोलम्न ब्रेक इत्यत्र नुत्त्वा ओक नुदन्तु। अधुना कर्सर स्वयं अग्रिमस्तम्भाय गतम् इति वयं पश्यामः। अधुना भवन्तः अपरं लेखनं लेखितुं शक्नुवन्ति। लेखमिमं वयं अलिग्न लेफ्ट, अलिग्न राइट, लेखस्य कृते बैकग्राउण्ड कलर योजनम्, अपि च लेखनं हाइलाइट करणम् इत्यादिभिः प्रकारैः आकर्षकं कर्तुं शक्नुमः। उदाहरणार्थं वयं बैकग्राउण्ड वर्णं स्थापयितुं लेखस्य किञ्चन भागं चिनुमः। अधुना बैकग्राउण्ड कलर इति चित्रकस्योपरि नुत्त्वा तत्र ग्रीन् 4 इति चिन्वन्तु। पश्यन्तु, चितलेखभागः हरितवर्णे परिवृत्तः अस्ति। एवमेव लेखस्य अन्यान्यभागेभ्यः अन्यान्यवर्णं दातुं शक्नुवन्ति। भवन्तः वृत्तपत्रे बैनर अपि योजयितुं शक्नुवन्ति। तन्निमित्तं ड्राइंग टूलबार मध्ये टेक्स्ट् इति विकल्पस्योपरि नुदन्तु। अधुना टेक्स्ट् बॉक्स इत्येतत् सञ्चिकायां रिक्तस्थाने स्थापयन्तु। टेक्स्ट् बॉक्स इत्यस्यान्तः बैनर इव अथवा विज्ञापनवत् दृश्यमानं यत्किमपि लेखनं लिखन्तु। अत्र वयं दिस् इस् अ न्यूजलेटर इति लिखामः। भवन्तः लेखस्यास्य कृते विशिष्टप्रभावान् अपि योजयितुं शक्नुवन्ति। उदाहरणार्थं प्रथमं टेक्स्ट् बॉक्स उपरि राइट क्लिक कुर्वन्तु। अनन्तरं मेन्यू मध्ये टेक्स्ट् इति विकल्पस्योपरि नुदन्तु। काचित् संवादपेटिका दृश्यते यत्र टेक्स्ट् अपि च टेक्स्ट् एनिमेशन इति द्वे टैब भवतः। टेक्स्ट् एनिमेशन इति टैब उपरि नुदन्तु। अत्र अधः इफेक्ट्स् इत्यत्र बहवः विकल्पाः सन्ति।
वृत्तपत्रे अस्माकं लेखनं यदि चकासनीयं तर्हि वयं ब्लिंक इति विकल्पं चिनुमः अनन्तरं ओक नुदन्तु पश्यन्तु थिस् इस् a न्यूज़लेटर इति लेखः निरन्तरं चकासते एवमेव एतादृशान् बहून् प्रभावान् ग्राफिक इत्येतान् अपि लेखाय दातुं शक्नुमः अधुना अग्रिमपुटे नूतनलेखनं लेखितुं इन्सर्ट् पिञ्जस्योपरि नुदन्तु अनन्तरं मैन्युअल् ब्रेक विकल्पस्योपरि नुदन्तु अधुना दृश्यमानायां संवादपेटिकायां पेज ब्रेक पिञ्जस्योपरि नुदन्तु अनन्तरं ओक पिञ्जस्योपरि नुदन्तु पश्यन्तु कर्सर अग्रिमपुटाय आगतम् अस्मिन्नपि पुटे पूर्वतनपुटवत् स्तम्भशैली वर्तते भवतां लेखने विद्यमानानां शब्दानां गणनां कर्तुं प्रथमं भवतां लेखनस्य कञ्चन भागं सम्पूर्णसञ्चिकां वा चिन्वन्तु अधुना मेन्युबार मध्ये टूल्स् इति विकल्पस्योपरि नुदन्तु अधुना ड्रॉप डाउन पेटिकायां वर्ड काउंट इति विकल्पस्योपरि नुदन्तु अधुना दृश्यमानायां संवादपेटिकायां भवता चितभागे सम्पूर्णसञ्चिकायां वा विद्यमानशब्दानां गणना दृश्यते एतस्यां चितभागे सम्पूर्णसञ्चिकायां वा विद्यमान अक्षराणां गणना अपि दृश्यते अक्षरपरिशीलनमिति यदा भवन्तः सञ्चिकायां टङ्कयन्ति तदा एव भवति टूल बार मध्ये ऑटो स्पेल चेक इति चित्रकस्योपरि नुदन्तु लेखनटङ्कनसमये यदि अक्षरदोषः भवति तर्हि राइटर स्वयं दोषयुतशब्दानाम् अधः रक्तरेखां विलिख्य अस्मान् संसूचयति उदाहरणार्थं वयं कैट् इति पदं यदि CAAT इति टङ्कयित्वा स्पेस नुदामः तर्हि तत् पदस्याधः काचित् रक्तरेखा दृश्यते परं यदा वयं तत्पदं परिष्कुर्मः तदा सा रेखा अपगच्छति एवमेव इतः प्राक् चर्चिताः सर्वे अपि विकल्पाः वृत्तपत्रे अपि अन्विताः भवन्ति एतेन वयम् अस्य पाठस्यान्तं प्राप्तवन्तः संक्षेपेण यदि वक्तव्यम् एतावता वयं वृत्तपत्रं कथम् आरचनीयम् अपि च तत्रस्थानि कतिचन कार्याचरणानि ज्ञातवन्तः अधस्थे लिंक मध्ये विद्यमानं वीडियो स्पोकेन ट्यूटोरियल् इत्यस्य सारांशं वदति यदि भवतां समीपे उत्तमं बैण्डविड्थ नास्ति तर्हि इदम् अवचित्य पश्यन्तु अयं प्रकल्पः ट्यूटोरियल् उपयुज्य कार्यशालां चालयति ये च ऑनलाइन परीक्षायाम् उत्तीर्णाः भवन्ति तेभ्यः प्रमाणपत्रमपि ददाति अधिकं ज्ञातुं contact@spoken-tutorial.org इति अणुसङ्केताय लिखन्तु स्पोकन ट्यूटोरियल प्रकल्पः टाक् टु अ टीचर इति प्रकल्पस्य भागः अस्ति प्रकल्पमिमं राष्ट्रियसाक्षरतामिशन ICT MHRD भारतसर्वकारः इति संस्था समर्थितवती अस्ति अधिकविवरणार्थं spoken-tutorial.org/nmeict-intro इत्यत्र पश्यन्तु पाठस्यास्य अनुवादकः प्रवाचकश्च IIT बाम्बेतः वासुदेवः धन्यवादः